इति क्रीडाविधि। सार्धपञ्चवादनसमयः। शत्रुघ्नः जागरितः। सः सदनस्य द्वारं तथा वातायनम् उद्घाट्य सहस्ररश्मिम् अनमत्। तदनन्तरं प्रद्युम्नम् उत्थापयत्। किं भोः, अद्य सत्वरम् उत्थितः? किम् अभवत्? किमपि न। त्वमपि सत्वरम् उत्तिष्ठ। अधुना मया गन्तव्यम्। अद्य रुग्णालये शस्त्रक्रिया वर्तते, समयः नास्ति। इत्युक्त्वा शत्रुघ्नः स्नानाय अगच्छत्। स्नानोत्तरं प्रातराशं खादित्वा रुग्णालयं प्रातिष्ठत्। तस्य रुग्णालयं सदनात् अन्तिकम् एव आसीत्। नैके रुग्णाः एतस्य वैद्यस्य चिकित्सोत्तरम् उत्तमम् आरोग्यम् आर्जयन्। गते शत्रुघ्ने प्रद्युम्नः अपि प्रातर्विधयः तथा अवशिष्टानि कार्याणि पूर्णीकृत्वा क्रीडाङ्गणं प्रातिष्ठत्। तत्र गत्वा एकाग्रतया क्रीडाभ्यासम् आरब्धवान्। सः कलाकोत्तरं विरामस्थाने आगत्य उपाविशत्। 11 एकस्मिन् उपाहारगृहं गत्वा सर्वे क्रीडापटवः यथेच्छं भोजनं कृतवन्तः। तदा तेषां क्रीडामार्गदर्शकः तान् सर्वान् एकम् अतिमहत्त्वपूर्णं वृत्तं कथितवान्। तदाकर्ण्य प्रद्युम्नः आनन्दितः। सार्धकलाकोत्तरं पुनश्च क्रीडाभ्यासः आरब्धः। सायङ्काले कार्याणि पूर्णीकृत्वा शत्रुघ्नः गृहम् आगच्छत्। प्रद्युम्नः न आगतः, अतः सः योगसङ्गीते नयनौ न्यमिलत्। 10 निमिषोत्तरं द्वारघण्टा वादिता। योगमुद्रायां व्यत्ययः आगतः, अतः सः क्रोधेन द्वारम् उद्घाटयत्। तव एतादृशं वर्तनं मह्यं नैव रोचते। नियमेन कुञ्चिकां नीत्वा गच्छ इति कतिवारम् उक्तं मया। इतः परं पुनः घटति चेत् द्वारं नैव उद्घाटयामि। किं भोः, आकर्णयसि किल? मन्दबुद्धि। सः पुनश्च नयनौ न्यमिलत्। सः एतावत् अजल्पत्, किन्तु प्रद्युम्ने न कोऽपि परिणामः। सः तु अन्यस्मिन् विचारे मग्नः आसीत्। किमपि अनुक्त्वा सः अवशिष्टानि कार्याणि कृतवान्। भोजनम् अपि कृतवान्। तदनन्तरं सत्वरम् असपत्। निशोत्तरं 9 दिवसः प्राकाशत्। शत्रुघ्नः जागर्ति तत्पूर्वमेव प्रद्युम्नः गृहात् बहिः प्रातिष्ठत्। सः क्रीडाङ्गणम् आगच्छत्। तत्र नैके युवकाः क्रीडाभ्यासं कुर्वन्तः आसन्। प्रद्युम्नः अपि क्रीडाभ्यासम् आरब्धवान्। कलाकद्वयपर्यन्तम् एकाग्रतया क्रीडापटुभिः सह वालीबाल् क्रीडायाः अभ्यासः प्रचलितः। तदनन्तरं श्रान्तः प्रद्युम्नः एकस्मिन् आसन्दे उपाविशत्। शैशवात् प्रभृतिः सः क्रीडाप्रेमी आसीत्। सर्वान् मोहान् परित्यज्य सः अविरतं क्रीडाराधनं करोति स्म। अधुना राष्ट्रस्तरीया प्रतियोगिता आसीत्, अतः सर्वे क्रीडापटवः अभ्यासं कुर्वन्तः आसन्। प्रद्युम्नः तु चिन्ताग्रस्तः। आसने उपविश्य सः व्ययगणनं कृतवान्। राष्ट्रस्तरीयप्रतियोगितानां क्रीडासाधनानि, नूतनानि वस्त्राणि, प्रवासमूल्यं तथा च प्रवेशमूल्यम् इत्येषां कृते धनस्य आवश्यकता आसीत्। 2 घनिष्ठौ सुहृदौ मातृगृहात् सुदूरं शत्रुघ्नस्य मातुलस्य सदने निवासाय आगतवन्तः। अतः गृहशुल्कं तु शून्यम् आसीत्। शत्रुघ्नस्य मासिक उत्पन्नेन तयोः निर्वाहः भवति स्म। इदानीम् एतावत् धनं कथम् एकत्रीकुर्यात् इत्यस्मिन् चिन्तने सः आकुलः आसीत्। तदा एव तस्य पुरतः एकः गौरः हस्तः प्रकटितः, यस्मिन् हस्ते कानिचन रूप्यकाणि आसन्। प्रद्युम्नः साश्चर्यम् अपश्यत्। तत्र एका युवती सस्मितं स्थितवती। नारायणी, त्वं कदा आगतवती? अद्य तव विधिमहाविद्यालये विरामः अस्ति वा? न हि, न कोऽपि विरामः। मया गन्तव्यम् एव, केवलं त्वत्कृते अत्र आगतवती। एतत् धनं स्वीकुरु।
चिंता मास्तु। अस्य धनस्य आवश्यकता नास्ति, स्वयमेव धनव्यवस्थापनं करोमि। प्रद्युम्न, तत् व्यवस्थापनं कथं करोषि, कदा करोषि? अद्य तु प्रवेशप्रक्रियाः अन्तिमदिवसः। तूष्णीं धनं गृहाण। मया एकवारं कथितं, मास्तु धनम्। आशावादी क्रीडापटुः अस्मि, न तु याचकः। निर्गच्छ इतः। प्रद्युम्न, एवं मा वद। अहं तव शुभमेव चिन्तयामि। यदि राष्ट्रस्तरीयां प्रतियोगितायां प्रविष्टुम् अर्हसि चेत् कुलदेवतां दुग्धाभिषेकं करोमि इत्येषा प्रतिज्ञा अस्ति मम। कृपया मा कुप्यतु। नारायणी, निर्गच्छ। इदं मम जीवनम्। इयं समस्या मया एव निवारणीया। स्त्रियाः साहाय्यं गृहीत्वा न कापि प्रतियोगितां जेतुम् इच्छामि। निर्गच्छ। प्रद्युम्नः सोद्वेगम् अवदत्। तत् आकर्ण्य नारायणी अपि सक्रोधम् अगच्छत्। किन्तु प्रद्युम्नस्य स्वाभिमानं दृष्ट्वा सा मनसि आनन्दितवती। किं कर्तव्यमूढः प्रद्युम्नः गृहं प्रत्यागच्छत्। शत्रुघ्नः प्रतीक्षां कृतवान्। सः अपि मित्रस्य कोपाविष्टं वर्तनं निरीक्ष्य आश्चर्यं कृतवान्। भोजनं कृत्वा तौ सुप्तवन्तौ। अन्यद्युः प्रद्युम्नः प्रातिष्ठत्। धनसमस्या नैव निवारिता। प्रवेशप्रक्रिया दिनद्वयोत्तरं समाप्स्यते, तत्पूर्वं धनस्य व्यवस्थापनं कुर्यात् इति चिन्ता आसीत्। पुनः चिन्तनम् आरब्धम्। नारायण्याः साहाय्यं स्वीकरोमि वा? अहं तया सह अयोग्यतया उक्तवान्। इदानीम् एनं प्रमादं निवारयामि। विधिवशात् तस्य पुरतः नारायणी पुनः आगतवती। किमस्ति? मया किञ्चित् वक्तव्यं। मम समयः नास्ति, अहं कार्यव्यस्ता। इदानीं महाविद्यालये अपि गन्तव्यं। सा कोपम् अनाटयत्। कृपया शृणु, मया सत्यमेव किञ्चित् वक्तव्यम्। अहङ्कारिणा सह संवादेन किं? निर्गच्छ। नारा, क्षमस्व। ह्यः अहं तुभ्यं कुपितवान्। तदर्थं विशिष्टं कारणमासीत्। तं विशिष्टं कारणं निवारयितुम् एव साहाय्यं कृतवती। किन्तु केचन जनाः केवलम् अहङ्कारं पालयन्ति। अहं क्षमां याचे। मत्प्रमादात् दुःखिता त्वम्। अस्तु, तव समीपे कति रूप्यकाणि सन्ति? तेषां रूप्यकाणां कापि आवश्यकता नास्ति वा? तर्हि वृथा किमर्थं पृच्छसि? तेषां रूप्यकाणां दानं कृतं मया। इदानीं निर्गच्छ। कृपया क्रोधं मा नाटय। अहं धनचिन्तया त्रस्तः अस्मि। ह्यः शत्रुघ्नः अपि चिन्ताकुलः मत्कृते। यदि त्वं साहाय्यं करोषि चेत् तव इच्छां पूरयामि। वद, किम् इच्छसि? एषा अव्यक्ता अनुरक्ता युवती मनसि एकाम् एव इच्छां पालितवती। सा किमपि अनुक्त्वा सस्मितं धनं दत्तवती। तद् धनं गृहीत्वा प्रद्युम्नः प्रवेशप्रक्रियां पूरयितवान्। सायङ्काले गृहं गत्वा शत्रुघ्नाय मिष्टान्नं दत्तवान्। शत्रुघ्नः निजमित्रस्य स्थायीभावं सम्यक् व्यजानीत्। कापि समस्या उद्भूता, किन्तु इदानीं निवारणम् अपि भूतम् इति सः अवगतवान्। मासार्धात् अनन्तरं प्रद्युम्नः क्रीडाकेन्द्रं गन्तुं सिद्धः। रेलयानस्थानके शत्रुघ्नेन सह अयं क्रीडापटुः आगतवान्। तत्र एकस्याः भित्तिकायाः पार्श्वे तस्य शुभचिन्तका निलीय स्थितवती। प्रस्थिते रेलयाने शुभास्ते पन्थानः सन्तु इति मनसि प्रार्थ्य सा ततः प्रस्थितवती। तदनन्तरं नियमेन प्रतिदिनं दूरचित्रवाण्यां क्रीडावाहिन्यां क्रीडास्पर्धायाः प्रसारणं सा दृष्टवती। प्रद्युम्नस्य काया वाचा मनांसि क्रीडाराधनाय एव अर्पितानि। एतस्य फलमपि निष्पन्नम्। एषः क्रीडापटुः राष्ट्रस्तरीयां क्रीडास्पर्धायां प्रथमक्रमाङ्कं प्राप्तवान्। प्रद्युम्नः पुनः तत्र एव आगतवान्, यत्र किञ्चित् कालात् पूर्वं तयोः कलहः जातः। नारायणी अपि तत्र आगतवती। यद्यपि अव्यक्तः तथापि सौहार्दः अनुरागः आसीत् खलु। नारायणी स्वस्य हृदयनाथस्य सानन्दम् अभिनन्दनं कृतवती। प्रद्युम्नः ताम् इच्छां पृष्टवान्। तस्याः इच्छाम् आकर्ण्य किञ्चित् आश्चर्यं कृतवान्।
किन्तु तदनन्तरं तौ प्रेमिकौ आमोदितौ। सुदूरं स्थित्वा सर्वमेव पश्यन् शत्रुघ्नः अस्मयत्। इति क्रीडाविधिः।